मिश्रस्य अभिषेकं कुर्यात्। ॐ तच्छिन्दूरावृणीमहे रातिं यज्ञाय रातिं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ सुवर्णं धर्मं परिवेदवेदम् इन्द्रस्यात्मानं दशधा चरन्तम् अन्तः समुद्रे मनसा चरन्तम् ब्रह्माणिन्दशहोतारमर्णे अन्तःप्रविष्टः शास्त्राजनानाम् एकः सन् बहुधा विचारः शतकशुक्राणि यत्रैकं भवन्ति सर्वे वेदा यत्रैकं भवन्ति सर्वे होतारो यत्रैकं भवन्ति समानसीन आत्मा जनानाम् अन्तःप्रविष्टः शास्ता जनानां सर्वा आत्मा सर्वा प्रजा यत्रैकं भवन्ति चतुर्होतारो यत्र सम्पदं गच्छन्ति देवैः समानसीन आत्मा जनानाम् ब्रह्मेन्द्रपत्नीं जगतः प्रतिष्ठाम् इव आत्मानकसवितानं बृहस्पतिम् चतुर्होतारं प्रतिशोनुभक्तम् वाचो वीर्यन्तपसान्वविन्दत अन्तःप्रविष्टशास्त्रमेतम् कट्टारकरूपाणि कुर्वन्तं विपश्चिम् अमृतस्य प्राणियज्ञमेतम् चतुर्होतॄणामात्मानं कवयो निचिक्रुः अन्तःप्रविष्टशतानमेतम् देवानां वहातु अमृतेन कृते यज्ञमेतम् चतुर्होतॄणामात्मानं कवयो निचिक्रुः कथं जीवः परिवेद विश्वा विश्ववारः विश्वमिदं गृह्णाति इन्द्रस्यात्मानिहितः पञ्चहोता अमृतं देवानामायुः प्रजानाम् इन्द्रकराजानकविजानमेतम् वाचोरात्मानं कवयो निचिक्रुः रश्मिकरश्मीनां मध्ये तपन्तम् ऋतस्य पदे कवयो निपान्ति य आण्डकोशे भुवनं बिभर्ति अनर्गण्यः सन्नतलोकान् विचष्टे यस्याण्डकोशकुशुष्ममाहुः प्राणमुल्बम् तेन कृतो हृदेनाहमस्मि सुवर्णं कोशकरजसा परिवृतम् देवानां वसुधानीं विराजम् अमृतस्य पूर्णां तामुपरां विचक्षते पादमिषण्ठो दुर्नकिराविवित्से येन तवः पञ्चदोतकृत्ताः उत वा षड्धा मनसोतकृत्ताः तमुषड्ढोतारविदभिः कल्पमानम् ऋतस्य पदे कवयो निपान्ति अन्तःप्रविष्टं कल्पानमेतम् अन्तश्चन्द्रमसि मनसा चलन्तम् सहैव सन्तं न विजानन्ति देवाः इन्द्रस्यात्मानमो षड्धा चलन्तम् इन्द्रो राजा जगतो यैषे सप्तहोता सप्तधा विभक्तः परेण तन्त्रं परिषिच्यमानम् अन्तरादित्ये मनसा चलन्तम् देवानां हृदयं ब्रह्मान्वविन्दत ब्रह्मैतद्ब्रह्मण उज्जभार अर्कव्यश्चोतन्तकसलिलस्य मध्ये आयस्मिन् सप्तवेरवः मेहन्ति बहुलाक्षश्रियम् बहुप्रश्वामिन्द्रगोमती अच्युतां बहुलाक्षश्रियम् सहरेवस्मित्तमः रेणुरिन्द्राय बिन्वते बहुपश्वामिन्द्रगोमती अच्युतां बहुलाक्षश्रियम् मह्यमिन्द्रो वियच्छतु शतकशतास्य युक्ता हरीणाम् अर्वाङ्गायातु वसुभिरश्मिरिन्द्रः प्रमहमाणो बहुलाक्षश्रियम् रश्मिरिन्द्रस्य पिता मे नियच्छतु तेजो मनुमनिन्द्रियम् मय्येमभ्यर्दधातु हरिः पतङ्गः पटलीषु वर्णः दिविक्षयो नभसाय एति स न इन्द्रः कामवहं ददातु पञ्चायञ्चक्रं हरिवर्तते पृथु हिरण्यज्योतिःसलिलस्य मध्ये अजस्रं ज्योतिर्नभसा सर्परेति स न इन्द्रः कामवहं ददातु सप्तयुञ्जनजगतमेकचक्रम् एको अश्वो वहति सप्तनामा द्विराभिचक्रमजरमजरम् ये देवा विश्वा भुवनानि तस्थु भद्रं पश्यन्नौपसे दुरग्रे तपो दीक्षामृषयस्वर्विदः ततः क्षत्रं बलमोजश्च जातम् तदस्मै देवा अभिसन्नमन्तु श्वेतकरश्मिन्वो भुज्यमानम् अपान्नेतारं भुवनस्य गोपाम् इन्द्रनिचित्युः परमे व्योमन् रोहिणीः पिङ्गला एकरूपाः शरन्देः पिङ्गला एकरूपाः शतसहस्राणि प्रयुतानि नाव्यानाम्। श्वेतो रश्मिः परिसर्वमिदन्दिवद प्रजापशून्धानि अस्माकम् ददातु। श्वेतो रश्मिः परिसर्वम् बभूव स्वन्मह्यम् पशून् विश्वरूपान् पतङ्गमस्तमसुरस्य मायया हृदा पश्यन्ति मनसा मनीषिणः। समुद्रे अन्तः कवयो विचक्षते मरीचीनाम् पदमिच्छन्ति वेदसः पतङ्गो वाचं मनसा बिभर्ति तान् गन्धर्वो रजगर्भे अन्तः तान् द्योतमानादशरीरं मनीषाम् मृतस्य पदे कवयो निपान्ति। ये ग्राम्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः अग्निस्तागपदे प्रभुमोऽप्तुदेवः प्रजापतिः प्रजया संविधानः दीतक्रस्तुवे सुवे युवमस्मासु नियच्छनम् प्रप्रयज्ञपनिन्दिरा। ये ग्राम्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः तेषामसप्तानाभिहरन्त्यरस्तु रायस्पोषाय सुप्रजास्त्वाय सुवीर्याय आरण्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः वायुस्ताकपदे प्रमुखोक्तदेवः प्रजापतिः प्रजया संविधानः इडायि सप्तम् देवा अन्वविन्दम् वहाहितम् आरण्याः पशवो विश्वरूपाः विरूपाः सन्तो बहुधैकरूपाः तेषां सप्ताना।